बुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातः महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मी नमोऽस्तुते महालक्ष्म्यष्टकम् स्तोत्रम् यः पठेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यम् प्राप्नोति सर्वदा एककाले पठेन्नित्यम् महापापविनाशनम् द्विकालम् यः पठेन्नित्यम् धनधान्यसमन्वितः त्रिकालम् यः पठेन्नित्यम् महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यम् प्रसन्ना वरदा शुभा इति इन्द्रकृतम् महालक्ष्म्यष्टकम्।